दशकम् 84 क्वचिदत तपनोपरागकाले पुरिनिदधत्कृतवर्मकामसूनो यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यं बहुतरजनताहिताय तत्र त्वमपि पुनर्विनिमज्य तीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलता कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवता कृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधू सरसं त्वमन्वयासीः सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचे न्यलैषीः रिपुजनकलहै पुनः पुनर्मे समुपगतैर्यति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्राग् अतिविमशा खलु राधिका निलिल्ये अपगतविरहव्यतास्तदाताः रहसि विदाय ददात तत्त्वबोधं परमसुखचिदात्मकोऽहमात्मेति उदयतो स्फुटमेव चेतसीति सुकरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवत्तमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवरनिवहैस्तवातपित्रा दुरितशमाय शुभानि पृच्छ्यमानैः त्वयि सति किमिदं शुभान्तरैरिति उरुहसितैरपि याजितस्तदासौ सुमहतीयजने वितायमाने प्रमुदितमेत्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसम्पुरेव बेजुः व्यपगमसमये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।